ओं गंगणपते नमः। ईश्वर सम्मोहन कवचम् आनंद भैरवी उवाच कवचं शृणु चास्यैव लोकनाथ शिवापते ईश्वरस्य परं ब्रह्म निर्वाण योगदायकम् कवचं दुर्लभं लोके नाम सम्मोहनं परम् कवचं ध्यानमात्रेण निर्वाण फलभाग् भवेत् अस्य किं तत्र माहात्म्यं तथापि तद्वदाम्यहम् केवलं ग्रन्थिभेदाय निजदेहानुरक्षणात् सर्वेषामपि योगीन्द्र देवानां योगिनां तथा भावादिसिद्धिलाभाय काय निर्मलसिद्धये प्रकाशितं महाकाल तव स्नेहवशादपि सर्वे मंत्राः प्रसिद्ध्यन्ति षण्मोहकवचाश्रयाः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् उदाहृतम् ईश्वरो देवता प्रोक्तस्तथा शक्तिश्च काकिनी कीलकं क्रूं तथा ज्ञेयं ध्यानसाधनसिद्धये हृदब्जभेदनार्थे तु विनियोगः प्रकीर्तितः एतत् श्रीषण्मोहन महाकवचस्य ब्रह्मा ऋषिरनुष्टुप् छन्दः ईश्वरो देवता काकिनी शक्तिः क्रूं कीलकं ध्यानसाधनसिद्धये हृदब्जभेदार्थे जपे विनियोगः प्रणवो मे पातु शीर्षं ललाटे च सदाशिवः प्रासादो हृदयं पातु बाहुजुग्मं महेश्वरः पृष्ठं पातु महादेव उदरं कामनाशनं पार्श्वे पातु कामराजो बालः पृष्ठतलन्तरं कुक्षिमूलं महावीरो ललितापतिरीश्वरः मृत्युञ्जयो नीलकण्ठो लिङ्गदेशं सदावतु लिङ्गाधो मुद्रिका पातु पादजुग्म उमापतिः अङ्गुष्ठं पातु सततं पार्वती प्राणवल्लभः गुल्फं पातु त्र्यम्बकश्च जानूनी जुवतीपतिः उरुमूलं सदा पातु मञ्जुघोषः सनातनः शिवनिदेशमापातु भैरवः क्रोधभैरवः लिङ्गदेशोद्गमं पातु लिङ्गरूपी जगत्पतिः हृदयाग्रं सदा पातु महेशः काकिनीश्वरः ग्रीवां पातु वृषस्थश्च कण्ठदेशं दिगम्बरः लम्बिकां पातु गणपो नासिकां भवनाशकः भ्रूमध्यं पातु योगीन्द्र महेशः पातु मस्तकम् मूर्ध्नि देशं मुनीन्द्रश्च द्वादशस्थो महेश्वरः द्वादशाम्भोरुहं पातु काकिनी प्राणवल्लभः नाभिमूलाम्बुजं पातु महारुद्रो जगन्मयः स्वाधिष्ठानाम्बुजं पातु सदा हरिहरात्मकः मूलपद्मं सदा पातु ब्रह्मेन्द्रो डाकिनीश्वरः कुण्डलिं सर्वदा पातु डाकिनी योगिनीश्वरः कुण्डली मातृका पातु वटुकेशः शिरोहरः राकिणी विग्रहं पातु वामदेवो महेश्वरः पञ्चाननः सदा पातु लाकिनी वज्रविग्रहं स्वस्थानं द्वादशारं च वीरः पातु शुकाकिनीं वीरेन्द्रः कर्णिकां पातु द्वादशारं विशासनः षोडशारं सदा पातु क्रोधवीरः सदाशिवः मां पातु वज्रनाथेश्वरीभयात् क्रोधभैरवः षट्चक्रं सर्वदा पातु लाकिनी श्री सदाशिवः षोडशाम्भोरुहान्तस्थं पातु धूम्राक्षपालकः दिङ्नाथेषु महाकायो मां पातु परमेश्वरः आकाशगङ्गा जटिलो द्विदलं पातु मे परम् गंगाधरः सदा पातु हाकिनीं परमेश्वरः हाकिनी परशिवो मे भ्रूपद्मं परिरक्षतु दण्डपाणीश्वरः पातु मनोरूपं विपत्रकं साधुकेशः सदा पातु मनुन्मन्यादिवासिनं पिङ्गक्षेशः सदा पातु भयभूमौ तनुं मम
उन्मनीस्थानकं पातु रोधिनी सहितं मम सुधाघटः सदा पातु ममानन्दादिदेवताम् आनन्दभैरवः पातु गूढदेशाधिदेवताम् मायामयोपहा पातु सुषुम्नानाडिका कलाम् ईडाकलाधरं पातु कोटिसूर्यप्रभाकरम् पिङ्गलामिहिरं पातु चन्द्रशेखर ईश्वरः कोटिकालानलस्थानं सुषुम्नायां सदावतु सुधासमुद्रो मां पातु रत्नकोटिमणीश्वरः शिवनाथः सदा पातु कुण्डलीचक्रमेव मे विष्णुचक्रं महादेवः कालरात्रः कुलान्वितं मृत्युजेता सदा पातु सहस्रारं सदा मम सहस्रदलगं शम्भुं स्वयंभू पातु सर्वदा सर्वरूपिणमीशानं पातु सर्वो हि सर्वदा सर्वत्र सर्वदा पातु श्रीनीलकण्ठ ईश्वरः सर्वबीजस्वरूपो मे बीजमालां सदावतु मातृकां सर्वबीजेषु मातृकार्णं शिवो मम अहङ्कारं हरः पातु करमालां सदा मम जलेरन्ये महाभीतौ पर्वतेषु न्यमण्डपे व्याघ्रभल्लुकमहिष पश्वादिभयदूषिते महारण्ये घोरयुद्धे गगने भूतले तले अत्युत्कटे शस्त्रघाते शत्रुचौरादिभीतिषु महासिंहभये क्रूरे मत्तहस्ती भये तथा ग्रहव्याधि महाभीतौ सर्पभीतौ च सर्वदा पिशाचभूतवेताल ब्रह्मदैत्यभयादिषु अपवादापवादेषु मिथ्यावादेषु सर्वदा करालकालिकानाथ प्रचण्डः प्रखरः परः उग्रः कपर्दिभीतं श्रीं कालाच्छन्नकरः कविः क्रोधाच्छन्नो महोन्मत्तो गरुडीशो महेशभृत् पञ्चाननः पञ्चरश्मिः पावनः पावमानकः शिखामात्रा महामुद्रां धारकः क्रोधभूपतिः द्रावकः पूरकः पुष्टः पोषकः पारिभाषिकः एते पान्तु महारुद्रां द्वाविंशति महाभयम् एते सर्वे शक्तियुक्तां मुण्डमाला विभूषिताः अहङ्कारेश्वराः क्रुद्धाः योगिनस्तत्त्वचिन्तकाः चतुर्भुजा महावीराः खङ्गखेटकधारकाः कपालशङ्खमालाढ्यां नानारत्नविभूषिताः किङ्किणीजालमालाढ्यां हेमनूपुरराजिताः नानालङ्कारशोभाढ्यां चन्द्रचूडाविभूषिताः सदानन्दयुताः श्रीदां मोक्षदाः कर्मयोगिनां सर्वदा भगवान् पातु ईश्वरः पान्तु नित्यशः ब्रह्मा पातु मूलपद्मं श्रीविष्णुः पातु षड्दलं रुद्रः पातु दशदल ईश्वरः पात्मनाहतं सदाशिवः पातु नित्यं षोडशारं सदा मम परो द्विदलमापातु षट्शिवाः पान्तु नित्यशः अपराः पान्तु सततं मम देहं कुलेश्वराः पूर्णं ब्रह्म सदा पातु सर्वाङ्गं सर्वदेवताः कालरूपी सदा पातु मनोरूपी शिरो मम आत्मलीनः सदा पातु ललाटं वेदवित्प्रभुः वाराणसीश्वरः पातु मम भ्रूमध्यपीठकं योगिनाथः सदा पातु मम दन्तावलिं दृढम् ओष्ठाधरो सदा पातु झिल्टिषो भौतिकेश्वरः नासापुटद्वयं पातु भारभूतिशोतिथीश्वरः गण्डजुग्मं सदा पातु स्थाणुकेशो हरीश्वरः कर्णदेशं सदा पातु अमरोर्धीश्वरो मम महासेनेश्वरस्तुण्डं मम पातु निरन्तरं श्रीकण्ठादिमहारुद्राहं श्वाङ्गग्रन्थिषु मातृकः मां पातु कालरुद्रस्य सर्वाङ्गकालसङ्क्षयः अकालतारकः पातु
उदरं परिपूरकहम् अगस्त्यादिमुनिश्रेष्ठाहं पान्तु योगीन ईश्वराहम् श्रीनाथेश्वर ईशानहं पातु मे शुक्मनाडिकाम् त्रिशूली पातु पूर्वश्यां दक्षिणे मृत्युनाशनहम् पश्चिमे वारुणी मत्तो महाकालः सदावतु उत्तरे चावधूतेषु भैरवः कालभैरवः ईशाने पातु शान्तिषु वायव्यां योगिवल्लभः मरुत्कोणे दैत्यहन्तां पातु मां सततं शिवः वह्निकोणे सदा पातु कालानलमुखम्बुजः ऊर्ध्वं ब्रह्मा सदा पातु अधोऽनन्तः सदावतु सर्वदेवः सदा पातु सर्वदेहगतं सुखम् ईहार्हा वल्लभः पातु कालक्षेशो गुणो मम रविनाथः सदा पातु हृदयं मानसं मम चन्द्रेशः पातु सततं भ्रूमध्यं मम कामदः वज्रदण्डधरः पातु रक्ताङ्गेशस्त्रिलोचनः बुधश्यामसुन्दरेशः पातु मे हृदयस्थलं सुवर्णवर्णगूर्वीशो मम कण्ठं सदावतु सिन्दूरजलधच्छन्नात् द्यर्कः शुक्रेश्वरो गलं नाभिदेशं सदा पातु शनिश्यामेश ईश्वरः राहुः पातु महावक्त्रः केवलं मुखमण्डलं केतुः पातु महाकायः सदा मे गुह्यदेशकम् इन्द्रादिदेवताः पान्तु परिवारगणैर्युताहं शिरोमण्डलदिग्रूपं पान्तु वैकुण्ठवासिनः भैरवा भैरवीयुक्ताहं सर्वदेहसमुद्भवाहं भीमदंष्ट्रा महाकायां मम पान्तु निरन्तरम् यज्ञभृङ्गीलकण्ठो मे हृदयं पातु सर्वदा उन्मत्तभैरवः पान्तु ईश्वरः पान्तु सर्वदा क्रोधो भूपतयः पान्तु श्रीमायामदनन्विताहम् इत्येतत् कवचं तारं तारक ब्रह्ममङ्गलं कथितं नाथ जत्रेण कुत्रापि न प्रकाशितं तव स्नेहवशात् एव प्रसन्नं हृदयान्वितां कृपां कुरु दयानाथ तवैव कवचाद्भुतं हिताय जगताङ्गोः विनाशायामृताय च पठितव्यं साधकेन्द्रैर्योगीन्द्रैरुपवन्दितं दुर्लभं सर्वलोकेषु सुलभं तत्त्ववेदिभिः असध्यं सत्य एदेवं पठनात् कवचस्य च धारणात् पूजनात् साक्षात् सर्वपीठफलं लभेत् काकचञ्चुपुटं कृत्वा सप्तधा पञ्चधा पिबं कवचं प्रपठेद् विद्वान् गूढसिद्धिनिबन्धनात् काकिनीश्वर संयोगं सुयोगं कवचान्वितम् ईश्वराङ्गं विभाव्यैव कल्पवृक्षसमो भवेत् एतत् कवचपाठेन देवत्वं लभते ध्रुवम् आरोग्यं परमं ज्ञानं मोहनं जगतां वसन् स्तम्भयेत् परसैन्यानि पठेद् वारत्रयं यदि शान्तिमाप्नोति शीघ्रं स षट्कर्मकर्णक्षमः आकाशाख्यारसलाली विषायासा विवर्जितः साधकः कामधेनुः स्यात् इच्छादिसिद्धिवाक् भवेत् सर्वत्र गतिशक्तिः स्यात् स्त्रीणां मन्मथरूपधृक् अणिमा लघिमा प्राप्ति गुणादिसिद्धिमाप्नुयात् योगिनी वल्लभो भूत्वा विचरेत् साधकग्रणीः यथा गुहो गणेशश्च तथा स मे पुत्रकः श्रीमान् कुलीनः सारज्ञः सर्वधर्मविवर्जितः शनैः शनैर्मुदा याति षोडशारे यतीश्वरः यत्र भाति शाकिनीशः सदाशिवगुरुप्रभुः क्रमेण परमं स्थानं प्राप्नोति मम योगतः मम योगं विना नाथ तव भक्तिः कथं भवेत् एतत् सन्मोहनाक्षस्य कवचस्य प्रपाठत वाणी वश्या स्थिरा लक्ष्मीं सर्वैश्वर्यसमन्वितः त्यागीता लभ्यते पश्चात्
निस्संगो विहरेत् शिवः सदाशिव मनोजाति सिद्धमन्त्रिर्मनोबलः इति श्री रुद्रजामलिम् उत्तरतन्त्रे महातन्त्रोदीपनीं सिद्धमन्त्रप्रकरणीं षट्चक्रप्रकाशे भैरवी भैरव संवादे अनाहतेश्वर सम्मोहनाख्यकवचं नाम 63तम पटलः। ॐ